वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः अद्य नवाह्निक महाभाष्ये नवमाह्निके स्वं रूपं शब्दस्याशब्दसंज्ञा इति सूत्रस्य न्यूनता परिहारः तथा अनुदित सवर्णस्य च प्रत्ययः इति सूत्रस्य व्याख्यानञ्च पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति स्वं रूपं शब्दस्याशब्दसंज्ञा इति सूत्रं प्रत्याख्यातं, प्रत्याख्याते तस्मिन् अथवा सूत्रसत्त्वेपि न्यूनता आगच्छति, तदर्थं कतिचन वचनानि वक्तव्यानि इति। तत्र प्रथमं वचनं वर्तते सित् तद्विशेषाणां वृक्षाद्यर्थं। विभाषा वृक्षमृग इत्यत्र सित्वेन निर्देशः कर्तव्यः विशेषज्ञापनाय इति। द्वितीयः अंशः पित् पर्यायवचनस्य स्वाद्यर्थम् इति। स्वे पुषः इत्यत्र स्वप् एवं निर्देशः कार्यः। किमर्थं? स्वस्य पर्यायस्य विशेषाणाञ्च ग्रहणार्थम् इति। जित् पर्यायवचनस्यैव राजाद्यर्थं। विभाषा इति सूत्रे राज ज इति जित्वेन निर्देशः कर्तव्यः। तेन पर्यायस्यैव ग्रहणं, स्वस्य ग्रहणं नास्ति, विशेषाणामपि ग्रहणं नास्ति। तृतीयः अंशः झित् तस्य च तद्विशेषणस्य च मत्स्यार्थम् इति। चतुर्थः अंशः अनुदित सवर्णस्य च प्रत्ययः इति सूत्रस्य व्याख्यानम्। ग्राहकसूत्रमिदम्। अत्र अप्रत्ययः इति प्रत्ययपर्युदासः किमर्थः इति विचारः। तत्रैव अप्रत्ययादेश इत्यन्मित्सोपसंख्यानं। केवलम् अप्रत्यय इत्युक्तौ न्यूनता आगच्छति, अतः अप्रत्यय आदेश टित्यन्मित्सोपसंख्यानम् इति वक्तव्यम् इत्युक्तम्। पञ्चमः अंशः भाव्यमानेन सवर्णानां ग्रहणं न। भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषायाः विवरणम्। विधीयमानेन नाम विधीयमानः स्वसवर्णस्य ग्राहकः न भवति इति। अन्तिमः अंशः अनुदित सूत्रे अन्ग्रहणं कर्तव्यं वा न वा इति। अन्ते तस्य प्रत्याख्यानं कृतं। व्यक्तिपक्षः जातिपक्षः एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः स्वं रूपं शब्दस्याशब्दसंज्ञा इति सूत्रम् अस्ति भवतु नाम, तथापि कतिचन विशेषाः न सिद्ध्यन्ति। तत्र लक्ष्यसिद्ध्यर्थं कतिचन वचनानि कर्तव्यानि। तेषु सित् तद्विशेषाणां वृक्षाद्यर्थम् इति एकं वचनं। विभाषा वृक्षमृग इति सूत्रं वर्तते एकवद्भावविधायकं। तत्र वृक्षस् मृगस् एवं रीत्या सिन्निर्देशः कर्तव्यः। किमर्थं? तद्विशेषाणां ग्रहणार्थम्। स्वे पुषः तत्रापि पिन्निर्देशः कर्तव्यः। स्वप् इति। तस्य
కిం ప్రయోజనం? పర్యాయవచనస్య తద్విశేషానాం స్వస్య చ గ్రహణం భవతి. జిత్ పర్యాయవచనస్యైవ ఇతి. జిత్ పర్యాయవచనస్యైవ. రాజ్ జ इति जित्वेन निर्देशः क्रियते. किमर्थं? पर्यायवचनस्य येन सभं तत्रैव राजपर्यायस्य ग्रहणं वर्तते. राजसभा, चन्द्रगुप्तसभा, तत्र प्रवृत्तिः नास्ति. तेन स्वरूपस्य विशेषाणाञ्च ग्रहणं नास्ति इति. अन्यद्वचनं वर्तते पक्षि मत्स्य मृगान् हन्ति. अनेन सूत्रेण ठक् प्रत्ययः विधीयते. अत्र झित् कर्तव्यम्, अर्थात् झकारेत् संज्ञकः. किमर्थं? तस्य नाम मत्स्य शब्दस्य स्वरूपस्य तद्विशेषाणाञ्च ग्रहणार्थम्. अनन्तरम् अनुदित् सवर्णस्य च प्रत्ययः, ग्राहकसूत्रं तस्य व्याख्यानं क्रियते. अनन्तरम् अप्रत्ययपदार्थः कः इति विवरणं भविष्यति. अप्रत्यय इत्यस्य न्यूनता वर्तते. अत एव अप्रत्ययादेशटित्किन्मित्सोपसङ्ख्यानम् इति वक्तव्यम्. केवलम् अप्रत्ययीचनेन निर्वाहः न भवति इति वार्तिकमारब्धम्. परन्तु तत्र टितः परिहारः उक्तः, पाठ्यांशे विव्रियते. ततः किमुक्तं? सर्वेषामेष परिहारः प्रत्यय आदेश टित् कित् मित् एतेषां सर्वेषां पर्युदासः मास्तु. सर्वेषामेष परिहारः भाव्यमानेन सवर्णानां ग्रहणं न. अनया परिभाषया यद्यदिष्टं तत्सर्वं सिद्ध्यति. अप्रत्ययः इति पर्युदासस्य वैयर्थ्यम् आपादितं तद्व्यर्थं सत् भाव्यमानेन सवर्णानां ग्रहणं न इति ज्ञापयति. ततः अन्ग्रहणं किमर्थम् इति विचारः कृतः. ततः अनुवृत्तिनिर्देशे, अनुवृत्तिनिर्देशः नाम अस्य च्वौ इत्यादौ सवर्णग्राहकत्वं न भवति. कथं तत्र सवर्णानां ग्रहणम् इति. तत्र समाधानमुक्तम्. अन्सवर्णस्य इति वचनं वर्तते, नाम अनुदित् सवर्णस्य. तत्सामर्थ्यात् इति समाधानमुक्तम्. अत्र व्यक्तिपक्षः जातिपक्षः इति पक्षद्वयम् उपस्थापितं वर्तते. व्यक्तिपक्षे अन्ग्रहणं कर्तव्यं, जातिपक्षे अन्ग्रहणं न कर्तव्यम् इति अन्ग्रहणं प्रत्याख्यातं जातिपक्षे. स्वं रूपं शब्दस्य शब्दसंज्ञा, एतत् सूत्रं पूर्वं प्रत्याख्यातं. तत्र स्वं रूपं शब्दस्य अशब्दसंज्ञा इति. स्वं रूपं शब्दस्य अशब्दसंज्ञा. स्वं रूपं शब्दस्य स्वं रूपम् इति सिद्ध्यत्येव, अतः सूत्रं मास्तु इत्युक्तं. तदनन्तरं किमुक्तम्? अशब्दसंज्ञा इति. शब्दसंज्ञास्थले स्वरूपस्य ग्रहणं मास्तु. तदर्थम् अशब्दसंज्ञा इति आवश्यकम्. अतः निषेधः अपेक्ष्यते. निषेधः इत्युक्तौ प्रतियोगिज्ञानम् आवश्यकम्. तदर्थं स्वं रूपं शब्दस्य इति विध्यंशस्य अनुवादः क्रियते इत्युक्तं. नाम शब्दसंज्ञास्थले स्वरूपस्य ग्रहणं मा भूत् इति. तदनन्तरं किमुक्तं? पूर्वस्मिन् पाठ्यांशे निरूपितं वर्तते तत्सर्वं. श्रान्ता षट्, श्रान्ता नान्ता च, तत्र शकारग्रहणं मास्तु. षट् स्वरूपस्यैव ग्रहणं स्यात् तर्हि शश् इति वर्तते. शश् इत्यस्यापि सिद्ध्यति, नान्तस्यापि सिद्ध्यति. ततः शकारग्रहणं मास्तु.
షకారగ్రహణం వ్యర్థం సత్ కిం జ్ఞాపయతి శబ్దసంజ్ఞాయాం స్వరూపస్య గ్రహణం నాస్తి ఇది జ్ఞాపయతి ఇత్యుక్తం. తదనంతరం ఏతత్ ప్రత్యాఖ్యాతం షడ్భ్యో లుక్. షడ్భ్యః ఇత్యత్ర షడ్భ్యः इति డాन्तः నిర్దేశः వర్తతే. తథాపి విభక్తేః లుకः పూర్వం జస్త్వస్య ప్రవృత్తిः నాస్తి, షష్ ఇత్యేవ తత్ర వర్తతే. అతః స్వరూపస్య గ్రహణాయ శాంతస్యాపి షట్ సంజ్ఞా వక్తవ్యా ఇది షగ్రహణస్య చారితార్థ్యం ప్రదర్శితం. అథవా జస్త్వమసిద్ధం ఇత్యపి గత పాఠే వివృతం వర్తతే. జస్త్వమసిద్ధం ఇతి ఏవం రీత్యా స్వరూపస్య గ్రహణం శబ్దసంజ్ఞాయాం నాస్తి. అతః స్వం రూపం శబ్దస్య శబ్దసంజ్ఞా ఇతి సూత్రం ప్రత్యాఖ్యాతం. ఇదానీం సూత్రమస్తి తథాపి స్వరూపస్య పర్యాయానాం తద్విశేషానాం చ తత్ర తత్ర గ్రహణార్థం కతిచన వచనాని అపేక్ష్యంతే. సిత్ తద్విశేషానాం వృక్షాద్యర్థం ఇది ప్రథమం వచనం. విభాష వృక్ష మృగ తృణ ధాన్య వ్యంజన పశు శకున్యశ్వ బడబ పూర్వాపరాధరోత్తరాణాం సమాహారద్వంద్వే ఏకవద్భావః అనేన సూత్రేణ విధీయతే. తత్ర సిన్నిర్దేశः కర్తవ్యः. వృక్షస్ మృగస్ కిమర్థం తద్విశేషానాం గ్రహణం భవతు ఇతి. తేన ప్లక్షన్యగ్రోధం తత్రైవ ఏకవద్భావः నతు తరువృక్ష తాదృశస్థలే అథవా పర్యాయస్థలే వా ఏకవద్భావస్య ప్రవృత్తిః నాస్తి. కేవలమత్ర విశేషానామేవ గ్రహణం. పరంతు న్యాయసిద్ధార్థానువాదకం ఇదం వచనం. కుతః తరువృక్షాదీనాం పర్యాయానాం యుగపత్ ప్రయోగः వర్తతే వా? నైవ వర్తతే. తథా ధవ వృక్ష ధవ విశేషः వృక్ష సామాన్య సామాన్య విశేషానాం పదార్థభేదः న వర్తతే. తర్హి సాహిత్యరూపచార్థः తత్ర న సంభవతి. అతః విశేషానామేవ తత్ర గ్రహణం వర్తతే. ఏవంచ న్యాయసిద్ధార్థానువాదకం ఏతద్వచనం అపూర్వతయా కర్తవ్య ఆవశ్యకత నాస్తి. ద్వితీయం వచనం వర్తతే పిత్ పర్యాయవచనస్య చ స్వాద్యర్థం ఇతి. స్వప్ ఇది పిన్నిర్దేశः కర్తవ్యः. కిమర్థం? స్వస్య పర్యాయానాం విశేషానాం చ గ్రహణార్థం. స్వే పుషః ఇది సూత్రం. కోవార్థः? కరణే ఉపపదే పుషధాతోః నముల్ ప్రత్యయः విధీయతే. తత్ర స్వస్య గ్రహణం వర్తతే, పర్యాయస్య గ్రహణం వర్తతే, విశేషానామపి గ్రహణం వర్తతే. ఏవంచ స్వపోషం పుష్ణాతి, ధనపోషం పుష్ణాతి, గోపోషం పుష్ణాతి ఇది. ఇదం వాచనికం. అన్యద్వచనం జిత్ పర్యాయవచనస్యైవ రాజాద్యర్థం ఇది. సభా రాజమనుష్యపూర్వా ఇది. తత్ర రాజమనుష్యపూర్వః సభా శబ్దాంతః తత్పురుషः నపుంసకే వర్తతే ఇది. అత్ర రాజ్ జ రాజన్ జ ఏవం రీత్యా తత్ర జిత్వేన నిర్దేశः కర్తవ్యः. కిమర్థం? పర్యాయవచనస్యైవ స్యాత్ అర్థాత్ ఈన సభం ఈశ్వర సభం తావన్మాత్రం. స్వస్య గ్రహణం నాస్తి, అతః రాజసభం ఇతి న భవతి, రాజసభ. ఏవం చంద్రగుప్త సభం ఇతి న భవతి, కింటు చంద్రగుప్త సభా ఇతి. అన్యద్వచనం వర్తతే జిత్ తస్య చ తద్విశేషానాం చ మత్స్యాద్యర్థం ఇతి. మత్స్యాద్యర్థం
झिन्निर्देशः कर्तव्यः नाम तस्य तद्विशेषाणाञ्च ततो वक्तव्यं तस्य च ग्रहणं भवति तद्विशेषाणाञ्च ग्रहणं भवति किमर्थं मत्स्याद्यर्थं किं सूत्रं पक्षि मत्स्य मृगान् हन्ति ठक् प्रत्ययः विधीयते अत्र झिन्निर्देशः क्रियते स्वरूपग्रहणे मत्स्यान् हन्ति मात्स्यिकः विशेषस्य ग्रहणं मत्स्य विशेषस्य तर्हि शाकुलिकः पर्यायग्रहणे न भवति अनिमिषान् हन्ति परन्तु अत्र न प्रवर्तते इदमपि वाचनिकं परन्तु अत्र एकः विशेषः वर्तते मत्स्यपर्यायवचनस्य न भवति इत्युक्तं परन्तु मत्स्यपर्यायवचनस्य एकस्य ठक् इष्यते कुत्र मैनिकः मीनान् हन्ति मैनिकः तदतिरिक्तस्थले मत्स्यपर्यायवचनस्य ठक् प्रत्ययः न भवति अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रस्य व्याख्यानं क्रियते इदं सूत्रं कीदृशं सवर्णग्राहकसूत्रमिदम् अत्र अनुदित्सवर्णस्य च अप्रत्ययः उदित्सवर्णस्य च अप्रत्ययः अत्र प्रत्ययः यौगिकः भवति एवं रूढ्यर्थः अपि तेन स्वीकर्तुं शक्यते अत्र प्रत्ययपदं यौगिकं वा रूढं वा इति विचारः अत्र उदित् उत् इत् यस्य सः उदित् अनुदित् सवर्णस्य च चकारात् स्वम् इत्यनुवर्तते षष्ठ्यन्ततया विपरिणम्यते एवञ्च अप्रत्ययः अण् उदिच्य सवर्णस्य ग्राहकः इति सूत्रार्थः अत्र विचारः क्रियते अप्रत्ययः इति किमर्थं नाम अप्रत्यय शब्दार्थः कः अर्थः इत्युक्तौ अविधेयपरः अत्र प्रत्ययशब्दः योगशक्त्या नाम प्रतीयते इति प्रत्ययः विधीयमानपरो वा अथवा रूढ्या प्रत्ययपरः शास्त्रसङ्केतितप्रत्ययपरः इति विशेषजिज्ञासा वर्तते यस्य प्रत्ययसंज्ञा विधीयते तस्य प्रतिषेधः इत्यभिप्रायेण समादधाति सनाशंसभिक्षवुः सनाशंसभिक्षवुः असाम्प्रतिके अत्र सनाशंसभिक्षवुः वु प्रत्ययः उकारादीनां प्रत्ययत्वेन प्रत्ययस्य सवर्णग्राहकत्वं नास्ति तदानीं सवर्णग्राहकत्व आपत्तिः नास्ति उकारादीनां प्रत्ययत्वेन न सवर्णग्राहकत्वं कुतः अप्रत्ययः प्रत्ययभिन्नः इति इदानीम् आक्षिपति अप्रत्ययः इत्युच्यते प्रत्ययभिन्नः इत्युक्तं प्रत्ययभिन्नः सनाशंसभिक्षवुः वु इत्यादयः तर्हि केवलं प्रत्ययपर्युदास एव स्यात् अत्यल्पमिदमुच्यते अप्रत्यय इति वचनं प्रत्ययमात्रपर्युदासः क्रियते तर्हि सर्वम् इष्टं संगृहीतं न भवति अतः किं वक्तव्यम् अप्रत्यय इत्यस्य स्थाने अप्रत्ययादेश टित् किन्मित्सूपसंख्यानं प्रत्यय आदेश टित् कित् मित् एतेषां सर्वेषामपि पर्युदासः कर्तव्यः प्रत्ययः पूर्वमुक्तं सनाशंसभिक्षवुः इति उदाहरणम् आदेशः इदम इष् इति स्वीकुर्मः किम् उदाहरणम् इतः इह इतः कथम् इदं शब्दात् पञ्चम्यन्तात्
तसिल् प्रत्ययः। तसिल् प्रत्यये इदमः ईशादेशः, इतः इति रूपं, पक्षे अस्मात्। एवं सप्तम्यन्तात् त्रल् प्रत्यये प्राप्ते तदपवादतया इदमो हः इति हप्रत्यये इह इति। अत्र इदम इष् त्रिमात्रिकः आदेशः प्राप्नोति। च्यदादीनामः इति प्राप्नोति, विशेषविहितत्वेन च्यदाद्यत्वं बाधित्वा इदम इष् इदं त्रिमात्रिकः, तर्हि आदेशोऽपि त्रिमात्रिकः प्राप्नोति। तदानीं किमुच्यते? अप्रत्ययादेशटित्किन्मित्सोपसङ्ख्यानम् इति। सवर्णग्राहकः न भवति इति। टिति उदाहरणं लविता, लवितुं, लुञि धातोः तृच् लविता, तुमनि लवितुम्। अत्र आर्धधातुकस्येड्वलादेः इति सूत्रेण इडागमः क्रियते। इट् इत्युक्तौ इ, स च ईकारोऽपि स्यात्। अर्थात् इडागमः इत्युक्तौ कदाचित् दीर्घोऽपि प्रसज्येत, अतः निषेधः क्रियते। किति उदाहरणं? बभूव, भुवो उग्लुङ्लिटोः उगागमः विधीयते। वकारः क्वचित् अनुनासिकोऽपि स्यात्, अतः सवर्णग्राहकत्व निषेधः। मिति हे अनड्वन् सम्बुद्धौ, अनुडुः शब्दात् सम्बोधनप्रथमैकवचनम्। अत्र किं भवति? अम्बु सम्बुद्धौ अम् अकारः विधीयते। सवर्णग्राहकत्वं यदि स्यात् तर्हि आकारोऽपि स्यात्। तद्व्यावृत्त्यर्थम् अप्रत्ययादेश टित्किन्मित्सोपसङ्ख्यानम् इति वचनं कर्तव्यम् इति। एतेषु टितः परिहारः उच्यते, ज्ञापकेन उच्यते। किं ज्ञापकं? ग्रहो लिटि दीर्घः, ग्रहः अलिटि दीर्घः। एकाचः ग्रहेः विहितः यः इट् वर्तते तस्य दीर्घः विधीयते, न तु लिटि। इटः यदि सवर्णग्राहकत्वं स्यात् तर्हि कदाचित् ईकारोऽपि भवति, तर्हि दीर्घविधानं व्यर्थं सत् न टिता सवर्णग्रहणम् इति ज्ञापयति। अतः टिति प्रयोजनं नास्ति इत्युक्तौ एतन्निरस्यति। नैतदस्ति ज्ञापकम्, एतत् ज्ञापकं न भवति। कुतः? ग्रहेः दीर्घ एव भवति, न तु ह्रस्वः। एतन्नियमार्थम् इदं सूत्रं चरितार्थं वर्तते। अतः अस्य सूत्रस्य ज्ञापकत्वप्रतिपादनं न युक्तम्। एवं स्थिते ज्ञापकान्तरम् उच्यते। किं सूत्रं? वृतो वा इति एकं सूत्रं। तस्य कः अर्थः? वृङ्वृभ्यां रदन्ताच्च इटः दीर्घः विकल्पेन भवति, लिटि तु न भवति। तरीता, तरिता, दीर्घे तरीता, दीर्घाभावपक्षे तरिता। अत्र अलिटि इत्यनुवर्तते, अर्थात् लिटि दीर्घः निषिध्यते। अन्यत्र दीर्घोऽपि सिद्ध्यति, ह्रस्वोऽपि सिद्ध्यति। कुतः? इट् सवर्णग्राहकत्वं, तर्हि कदाचित् दीर्घः क्वचित् ह्रस्वः, वाग्ग्रहणं व्यर्थं स्यात्। व्यर्थं सत् ज्ञापयति टिता सवर्णानां ग्रहणं न इति। अप्रत्यय इत्यपेक्षया लघुना उपायेन परिहारः उच्यते। अप्रत्ययः अप्रत्ययादेश टित्किन्मित्सोपसङ्ख्यानम् इति गुरुभूतं वचनं कर्तव्यम्। तदपेक्षया भाष्ये किमुच्यते? सर्वेषामेष परिहारः। सर्वेषामपि प्रत्यय टित् कित् मित् आदेश
సర్వేషామపి ఏషః పరిహారः. కోయం పరిహారः? భావ్యమానేన సవర్ణానాం గ్రహణం న. పరిభాష వర్తతే. భావ్యమానేన సవర్ణానాం గ్రహణం న భవతి. గ్రహణం ఇది భావే ల్యుట్ ప్రత్యయः. భావ్యమానేన నామ విధీయమానేన ఇది. సవర్ణానాం తత్ర ఉభయప్రాప్తౌ కర్మణి, కర్మణి షష్ఠి. భావ్యమానేన ఇది కర్తరి తృతీయా విభక్తిः. एवञ्च को वार्थः? अस्याः परिभाषायाः विधीयमानः सवर्णान् न गृह्णाति. अर्थात् सूत्रप्राप्तम् अनुदित् सवर्णस्य इति सूत्रेण प्राप्नोति, अथवा जातिपक्षेण अत्वजात्यवच्छिन्नाः सर्वेपि अकारव्यक्तयः एवं गुणाभेदकत्वपक्षः. तस्मिन् पक्षे जातिपक्षे गुणाः अभेदकाः. एवञ्च उदात्तत्वादिधर्माणां भेदकत्वं नास्ति इति पक्षे प्राप्तस्य सर्वस्यापि निषेधः वर्तते. प्रत्ययपदं रूढं भवति. को वार्थः? शास्त्रसङ्केतितप्रत्ययपरः. शास्त्रसङ्केतितप्रत्ययः प्रत्ययपदस्य प्रकृते अर्थः. यदि यौगिकं स्यात् तर्हि को वार्थः? विधीयमानस्य स्वसवर्णग्राहकत्वनिषेधः. तदानीम् अनुदित्सूत्रप्राप्तस्य निषेधः भवति. परन्तु जातिपक्षप्राप्तस्य निषेधः न भवति. गुणाभेदकत्वपक्षप्राप्तस्यापि निषेधः न भवति. अतः तद्वारणार्थं भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषा अवश्यम् अंगीकार्या. संज्ञापरत्वेपि एवम् अप्रत्ययः इति पर्युदास वैयर्ध्यं तत्र आक्षिपति. प्रत्यये भूयान् परिहारः. अनभिधानात् प्रत्ययः न सवर्णान् ग्रहीष्यति. प्रत्यये भूयान् परिहारः. को वार्थः? अर्धस्य अनभिधानात् प्रत्ययः स्वसवर्णान् न ग्रहीष्यति इति. तत्र भाष्यं कथमस्ति? यानि हि प्रत्ययः सवर्णग्रहणेन गृह्णीयात् इति भाष्यम्. यदि अप्रत्ययः इति पर्युदासः न स्यात् तर्हि सनाशंसभिक्षवुः. तत्र उ इत्यनेन ह्रस्वस्य ग्रहणं वर्तते, परन्तु दीर्घप्लुतयोरपि ग्रहणापत्तिः इत्युच्यते. तर्हि दीर्घस्य प्रत्ययत्वम् अङ्गीकार्यं, प्लुतस्यापि प्रत्ययत्वम् अङ्गीकार्यं. परन्तु प्रत्ययत्वं तेषां तयोः अङ्गीकर्तुं न शक्यते. कुतः न शक्यते? अर्धस्य अनभिधानात्. तयोः न हि तयोः अर्धस्य अभिधानमस्ति. अर्थवाचकत्वं उ इति प्रत्ययस्य वर्तते, उ इत्यस्य वर्तते. दीर्घस्य नास्ति, एवं प्लुतस्यापि नास्ति. एवञ्च अर्थ अनभिधानात् सवर्णग्राहकत्वं नास्ति. कुत्र? सनाशंस भिक्षवुः इत्यादि प्रत्ययस्थले. एवञ्च संज्ञापरत्वेपि, संज्ञापरत्वं नाम अप्रत्यय इति शास्त्रसङ्केतितप्रत्ययपरम्. यौगिकत्वे अप्रत्ययपदस्य वैयर्ध्यं पूर्वमुक्तं. संज्ञापरत्वेपि पर्युदासस्य वैयर्ध्यम्. इत्थं यौगिकत्वे संज्ञायाञ्च अप्रत्यय इति पर्युदासस्य, प्रत्ययपर्युदासस्य वैयर्थ्यम् उक्तम्. एवमुक्ते प्रयोजनं दर्शयति. इदं तर्हि प्रयोजनम्. अप्रत्यय इति पर्युदासस्य प्रयोजनं वर्तते. किं प्रयोजनम् इत्युक्तौ
వర్ణ సమామ్నాయస్థానామేవ గ్రాహకత్వం ఇది. వర్ణ సమామ్నాయస్థానామేవ గ్రాహకత్వ బోధనాయ అప్రత్యయ పర్యుదాసః. నామ వర్ణ సమామ్నాయస్థానామేవ గ్రాహకత్వం నేతరేషాం ఇది. తత్ర పంక్తిః తస్య సమన్వయः మయా క్రియతే. ఇహ కేచిత్, కేచిత్ నామ ప్రత్యాహార శబ్దైః అనాదిభిః వర్ణసమామ్నాయస్థాః. కేచిత్ వర్ణసమామ్నాయస్థాః. వర్ణసమామ్నాయస్థాః కీదృశాः? ప్రత్యాహార శబ్దైః అనాదిభిః వర్ణసమామ్నాయస్థాః నామ కేచిత్. కేచిత్ ప్రతీయంతే. భాష్యం కిమస్తి? కేచిత్ ప్రతీయంతే. ఇహ కేచిత్ ప్రతీయంతే. కేచిత్ వర్ణసమామ్నాయస్థాః ప్రతీయంతే బోధ్యంతే ఇతి. తైః హ్రస్వైః వర్ణసమామ్నాయే అనిర్దిష్టాః ప్రత్యాయ్యంతే. వర్ణసమామ్నాయే దీర్ఘాః అనిర్దిష్టాః. దీర్ఘాః న సంతి అయవన్ రళక్. అనిర్దిష్టాః దీర్ఘాః ప్రత్యాయ్యంతే. నామ ప్రత్యాహార శబ్దైః ఏ వర్ణసమామ్నాయస్థాః బోధ్యంతే తైః అనిర్దిష్టాః దీర్ఘాః బోధ్యంతే. కుతః? అంత్వేన అనుదిత్ సవర్ణస్య ఇది గ్రాహక సూత్ర బలాత్. ప్రత్యాయ్యమానానాం గ్రాహకత్వం న. ప్రత్యాయ్యమానానాం గ్రాహకత్వం స్వసవర్ణ గ్రాహకత్వం నాస్తి. అప్రత్యయ ఇది పర్యుదాసేన ప్రత్యాయ్యమానానాం దీర్ఘానాం సవర్ణ గ్రాహకత్వం వక్తుం న శక్యతే ఇతి. తత్ర ఆక్షిపతి కం పునః దీర్ఘః సవర్ణగ్రహణేన గృహ్ణీయాత్ ఇతి. దీర్ఘస్య సవర్ణగ్రాహకత్వం నాస్తి ఇత్యుచ్యతే, పరంతు దీర్ఘః స్వసవర్ణం కం గృహ్ణాతి ఇది విచారణీయం. దీర్ఘః హ్రస్వం గృహ్ణాతి వా? న. దీర్ఘః ద్విమాత్రికः, హ్రస్వः ఏకమాత్రికः. యత్నాధిక్యాత్ హ్రస్వం న గృహ్ణాతి. ప్లుతం గృహ్ణాతి వా? ప్లుతः అన్ న భవతి. అనంత్వాత్ ప్లుతం న గృహ్ణాతి. అన్గ్రహణేన వర్ణసమామ్నాయస్థానాం గ్రహణాత్ తేషామేవ సవర్ణగ్రాహకత్వం. ప్రత్యాయ్యమానస్య గ్రాహకత్వమేవ నాస్తి. అతః అప్రత్యయగ్రహణం వ్యర్థం. సిద్ధాంతి సమాదధాతి అప్రత్యయగ్రహణం వ్యర్థం సత్యం. తద్వ్యర్థం సత్ భావ్యమానేన సవర్ణానాం గ్రహణం నా ఇది పరిభాషాం జ్ఞాపయతి. అప్రత్యయ ఇత్యుక్తౌ ప్రత్యయపదం, పరంతు భావ్యమానేన భావ్యమానః నామ విధీయమానः. విధీయమానः ప్రత్యయ ఆదేశ ఆగమ సర్వోపి భవతి. పరంతు ఏకదేశానుమత్యా సర్వానుమతిః. యద్యద్విధీయమానం తత్సర్వం సవర్ణగ్రాహకం న భవతి. భావ్యమానేన సవర్ణానాం గ్రహణం నాస్తి ఇతి. ఇదానీం అన్యః విషయः అనుదిత్ సవర్ణస్య చ ప్రత్యయः. అత్ర సూత్రే అన్గ్రహణం కిమర్థం ఇతి. అత్ర పక్షద్వయం వర్తతే, వ్యక్తిపక్షः జాతిపక్షः. వ్యక్తిపక్షే తత్తద్వ్యక్తీనాం గ్రహణం, జాతిపక్షే తజ్జాత్యవచ్ఛిన్నానాం సర్వేషామపి గ్రహణం. వ్యక్తిపక్షే స్వసవర్ణ గ్రహణాయ అన్గ్రహణం ఆవశ్యకం. పరంతు జాతిపక్షే ప్రత్యాహారేషు ఏవం అస్యచ్వౌ అస్య ఇతి అస్తి. తత్ర సర్వేషాం గ్రహణం నాస్తి. గ్రహణాభావాత్
उदित सवर्णस्य च प्रत्ययः तदेव भवतु। अर्थात व्यक्तिपक्षे अन्ग्रहणं भवतु, जातिपक्षे प्रत्याहारेषु एवं अनुवृत्तिनिर्देशस्थले नाम अस्यच्वौ तत्र सर्वेषां ग्रहणं भवति। व्यक्तिपक्षे ग्रहणाभावेपि जातिपक्षे भवत्येव। अतः अन्ग्रहणं मास्तु इति प्रश्नकर्तुः आशयः। उदित सवर्णस्य च प्रत्ययः इति। अन् सवर्णस्येति स्वर अनुनासिक्य कालभेदात्, स्वर आनुनासिक्य कालभेदात् इति। अन् सवर्णस्य ग्राहकः इत्युच्यते, परन्तु यत्र स्वरभेदः वर्तते, आनुनासिक्य भेदः वर्तते, कालभेदः वर्तते, तत्र अन् स्वसवर्णग्राहकः न भवति, परन्तु तेषामपि ग्रहणम् इष्टं। तदर्थं कश्चन प्रयत्नः कर्तव्यः। विना प्रयत्नं सवर्णग्राहकत्वं न सिद्ध्यति। तदर्थमेव अन्सवर्णस्य इति प्रयत्नः क्रियते इति। पुनः आक्षिपति यत्र प्रत्याहारग्रहणे सवर्ण अग्रहणम् अनुपदेशात् इति। अर्थात अक्षरसमाम्नाये दीर्घादयः नोपदिष्टाः, अतः अनुपदेशात्, अनुपदेशात् नाम वर्णसमाम्नाये दीर्घादीनाम् अनुपदेशात् अकारादिभिः सवर्ण अग्रहणम्, अकारादिभिः आकारादीनां ग्रहणं न स्यात्। कुतः? यथा जातीयकानां संज्ञा कृता तथा जातीयकानां सम्प्रत्यायिका भवति। तुल्यजातीयकानां प्रकृते अकारस्य आकृतिः अन्या, आकारस्य आकृतिः अन्या इति। तेषाम् अकारादिभिः दीर्घादीनाम् अनुपदेशात् ग्रहणं न स्यात् इति। ह्रस्वाः अनुपदिष्टानपि दीर्घान् सम्प्रत्याययिष्यन्ति। ह्रस्वाः अनुपदिष्टानपि दीर्घान् सम्प्रत्याययिष्यन्ति इति केनचित् उक्तम्। एवमुक्ते आक्षिपति प्रतीयमानैः नाम प्रत्याहारबोध्याः ये अकारादयः वर्तन्ते तैः दीर्घाः सम्प्रत्यायन्ते इति वक्तुं न शक्यते। कुतः? उच्चार्यमाणानामेव सम्प्रत्यायकत्वात्। वर्णसमाम्नाये दीर्घानाम् उच्चारणम् अस्ति वा? नास्ति। शब्दस्य अवचनं, शब्दस्य अकारादिभिः अवचनं दीर्घादीनां प्रत्यायनं नास्ति। अकारादिभिः दीर्घादीनां बोधकत्वं तत्र नास्ति इति समाधानमुच्यते। अर्थात् एतावता किम् आगतं? दीर्घाः अनुपदिष्टाः, अतः दीर्घानाम् अनुच्चारणात् ह्रस्वैः तेषां ग्रहणं न भवेत् इत्युक्तौ समाधीयते। एवं तर्हि वर्णपाठे एव उपदेशः करिष्यते इति। वर्णपाठे एव उपदेशः। अनुदित सूत्रेण अकारादिभिः आकारादीनाम् उपदेशः, उपदेशः नाम बोधनं प्रत्यायनं वर्णपाठे एव भवति। अकारादिभिः आकारादीनाम्
उपदेशः नाम अपूर्वतया उच्चारणम् इत्यर्थः न। अनुदित्सवर्णस्य इति सूत्रेण अकारादिभिः आकारादीनां ग्रहणं भविष्यति इति करिष्यते। करिष्यते नाम व्याख्यास्यते। एवं रीत्या व्याख्यानं क्रियते इत्युक्तौ पुनराक्षिपति यदि वर्णपाठे उपदेशः इत्युच्यते। वर्णपाठे उपदेशः कथम्? अवरकालत्वात् परिभाषायाः अनुपदेशः। अवरकालत्वात् परिभाषायाः अनुपदेशः। परिभाषायाः अनुदित्सवर्णस्य च प्रत्ययस्य परिभाषात्वं कथम्? यथा परिभाषासूत्रं सर्वत्र व्याप्नोति शास्त्रे तत्तत् कार्यनिर्वाहाय इष्टसम्पादनाय एवं संज्ञासूत्रमपि यत्र यत्र अपेक्ष्यते तत्र सर्वत्र व्याप्नोति। अतः संज्ञायाः कदाचित् परिभाषात्वेन व्यवहारः वर्तते। अतः परिभाषायाः अनुदित्सवर्णस्येति ग्राहकसूत्रस्य अवरकालत्वात् अनन्तरकालिकत्वात् वर्णोपदेशः आदौ तदुत्तरकालिकः कः भवति? ग्राहकसूत्रस्य उपदेशः। एवञ्च प्रत्याहारसूत्रकाले ऐवन् ऋळक् इति काले अनुदित्सवर्णस्य इति सूत्रस्य ग्राहकसूत्रस्य निष्पत्तिः नास्ति। तर्हि तेन वर्णपाठे दीर्घानां प्रत्यायनं कथं कर्तुं शक्यते इति आक्षेपः कृतः। पुनराक्षिपति किं परा सूत्रात् क्रियते अवरकालेति? अत्र आक्षेपः किं परा सूत्रात् क्रियते इति। अवरकाल ऐवन् ऋळक् तदनन्तरम् अनुदित्सवर्णस्य अतः अवरकालिकी एषा इत्युच्यते वा अनन्तरकालिकः अयं योगः इति। अर्थात् प्रत्याहारसूत्रात् प्रत्याहारसूत्राणि नाम ऐवन् इत्याद्यपेक्षया परस्मिन् काले क्रियते अनुदित्सवर्णस्य। अतः अवरकालिकत्वं वा इति प्रश्नः उच्यते। न सर्वदा अवरकालैव, न केवलम् उपदेशोत्तरम्। उपदेश अनन्तरमिति हेतोः अवरकालत्वं न, किन्तु अर्धक्रमम् अनुसृत्यापि अनुदित्सूत्रस्य अवरकालिकत्वं। कथं? वर्णानाम् उपदेशः उपदेशोत्तरकाल इत्संज्ञा, इत्संज्ञोत्तरकालः प्रत्याहारः, प्रत्याहारोत्तरकाल सवर्णसंज्ञा, तुल्यास्य प्रयत्नं सवर्णं, तदुत्तरम् अनुदित्सवर्णस्य च प्रत्ययः इति ग्राहकसूत्रम्। अतः अवरकालत्वात् वर्णपाठे ग्राहकसूत्रेण ह्रस्वाः दीर्घान् न प्रत्याययन्ति। तस्मात् उपदेशः कर्तव्यः। उपदेशः नाम अन्ग्रहणम् आवश्यकम्, अन्ग्रहणं कर्तव्यं। कस्मिन् पक्षे? व्यक्तिपक्षे इति। अयं विचारः व्यक्तिपक्षे प्रवृत्तः इति ज्ञेयः। अनुवृत्तिनिर्देशे सवर्णग्रहणम् अनन्त्वात् इति आक्षेपः। अनुवृत्तिनिर्देशे अनन्त्वात् सवर्णग्रहणम् इति। अनुवृत्तिनिर्देशः को वार्थः? वृत्तिः, वृत्तिम् अनुगतः। वृत्तिः नाम वर्णसमाम्नायम् अनुगतः तत्सदृशः अनुवृत्तिः। वर्णसमाम्नायस्थः यः अकारः तत्सदृशः अकारः अस्य च्वौ इत्यादौ वर्तते। तस्य निर्देशः अनुवृत्तिनिर्देशः नाम स्वरूपेण उच्चारणम्। तथा च अनुवृत्तिनिर्देशः नाम अस्य च्वौ। तत्र अकारादेः स्वसवर्णग्राहकत्वं न प्राप्नोति। कुतः न प्राप्नोति? अनन्त्वात्। वर्णसमाम्नायस्थ अकाराद्यपेक्षया भिन्नत्वात्।
एवं आक्षेपे समादधाति अन् सवर्णान् गृह्णाति अन् सवर्णान् अनुदित् सवर्णस्य इति वचनं वर्तते वचन सामर्थ्यात् अन् अन् सदृशः अन्ग्रहणेन ग्रहीष्यते इति एवञ्च अस्य च्वौ इत्यादावपि अकारस्य सवर्णग्राहकत्वं सिद्ध्यति वचन सामर्थ्यादित्युक्तम् इदानीं शङ्का क्रियते वचन सामर्थ्यादिति वक्तुं न शक्यते अकः सवर्णे दीर्घः अक् इति प्रत्याहारः तत्र ककारचिह्नं वर्तते तेन चिह्नेन सोऽयम् इति प्रत्यभिज्ञा जायते सोऽयं नाम वर्णसमाम्नायस्थः यः अकारः स एव अयम् इति प्रत्यभिज्ञा जायते तेन सवर्णग्राहकत्वस्य सिद्धत्वेन वचनस्य सामर्थ्यं नास्ति अस्य च्वौ इत्यादौ दोषः तदवस्थ एव किल इत्युक्तौ आकृतिपक्षः अवश्यम् आश्रयणीयः आकृतिपक्षम् आश्रित्य सिद्धान्तः क्रियते किमुच्यते सवर्णे अन्ग्रहणमपरिभाष्यम् आकृतिग्रहणात् इति सवर्णे अनुदित् सवर्णस्य च प्रत्ययः इति सूत्रे अन्ग्रहणमपरिभाष्यम् अन्ग्रहणस्य आवश्यकता नास्ति कुतः नास्ति आकृतिग्रहणात् इति जातेः साक्षात् उच्चारणं न सम्भवति अतः नान्तरीयकत्वेन व्यक्तेः उच्चारणम् तत्र पुनः शङ्का क्रियते ननु च अन्या आकृतिः अकारस्य अन्या आकृतिः आकारस्य नाम अकारस्य आकृतिः अन्या आकारस्य आकृतिः अन्या अतः अकारेण आकारस्य ग्राहकत्वं कथम् इत्युक्तौ परिहरति अनन्यत्वाच्च इति श्रवणभेदेन तत्र भेदः अनुभूयते परन्तु अयं भेदः जातिभेदसाधकः न भवति अत्वम् अकारे वर्तते आकारेपि वर्तते एव वर्तत एव ह्रस्वदीर्घयोः आकृतिभेदः नास्ति इति पुनः साधयति कुतः अनेकान्तो हि अनन्यत्वकरः अनेकान्तः अनन्यत्वकरः अन्यत्वं न करोति अनेकान्तः नाम अनियमेन भेदः यत्र अनियमेन भेदः वर्तते अनियमेन भेदः सः अन्यत्वकरः न करोति अर्थात् कदाचित् अभेदः वर्तते कदाचित् भेदः वर्तते तादृशः अनियतः भेदः अन्यत्वकरः न भवति उदाहरणे कृष्णगौः कपिलगौः अत्र गुणकृतः भेदः गौः इति प्रतीत्य अभेदोऽपि वर्तते एवञ्च अभेदसमानाधिकरणः भेदः अन्यत्वं न करोति नाम भेदसाधकं न भवति यत्र गोत्व अश्वत्वाभ्यां भेदः नियततया वर्तते स एव अन्यत्वकरः भवति प्रकृते ह्रस्वः दीर्घः तत्र अवर्णः अयम् अकारः इति एकाकारा बुद्धिः जायते अतः आकृतिभेदः नास्ति सवर्णे अन्ग्रहणम् अपरिभाष्यम् आकृतिग्रहणात् अन्यत्वम् इति स एव अर्थः वार्तिकान्तरं वर्तते पाठान्तरं वर्तते पूर्ववार्तिके किमुक्तम् आकृतिग्रहणात् जातिपक्षाश्रयणेन ग्राहकसूत्रे अन्ग्रहणम् अपरिभाष्यम् इति आकृतिग्रहणात् इत्युक्तं तत्र जातेः प्राधान्यं जातिमात्रस्य प्राधान्यं तत्र अत्र कल्पे नाम आकृतिग्रहणादन्यत्वम् इति अत्र कल्पे अनन्यत्वे आकृतिग्रहणं हेतुः नाम आकृतिश्च विशेषणत्वेन आश्रीयते आकृतिग्रहणात् अनन्यत्वम्
అర్థాత్ అభేద ప్రత్యయ హేతు భవతి. ఆకృతి గ్రహణాత్ అనన్యత్వం అభేద ప్రత్యయ హేతు ఏవంచ సర్వవ్యక్తీనాం గ్రహణం సిద్ధ్యతి. ఏవం రీత్యా అన్గ్రహణం అపరిభాష్యం ఆకృతి గ్రహణాత్ అథవా ఆకృతి గ్రహణాత్ అన్యత్వం ఇతి.